इत्थं शरत् स्वच्छजलं पद्माकरसुगन्धिना न्यविशद्वायुना वातं स गोपालकोच्युतः कुसुमितवनराजिषुष्मिभृङ्ग द्विजकुलघुष्टसर सरिन्महीध्रम् मधुपतिरवगाह्य चारयन् गाः सह पशुपालबलश्चुकुज वेणुम् आश्रुत्य वेणुगीतं स्मरोदयम् काश्चित् परोक्षं कृष्णस्य स्वसखीभ्यो न्वर्णयन् तद्वर्णयितुमारब्धाः स्मरन्त्य कृष्णचेष्टितं नाशकन् स्मरवेगेन विक्षिप्तमनसो नृप हा पीडं नटवरवपुः कर्णयो कर्णिकारं बिभ्रद्वासकनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुदया पूरयन् गोपवृन्द वृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः इति वेणुरवं राजन् सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रियः सर्वा वर्णयन्त्योभिरेमेरे अक्षण्वतां फलमिदं न परं विदामः सख्यपशूननु विवेशयतोर्वयस्यैः वक्त्रं व्रजेशसुतयोरनुवेणुजुष्टं येर्वाणि पीतमनुरक्तकटाक्षमोक्षम् चूतप्रवाळबर्हस्तबकोत्पलाब्जमालानुवृत्त परिधानविचित्रवेषौ मध्ये विरेजतुरलं पशुपालगोष्ठ्यां रङ्गे यथा नटवरौ क्व च गायमानौ गोप्यः किमाचरदयं कुशलं स्म वेणुर्दामोदराधरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदिन्यो हृष्यत्वचोश्रुमुमुजुस्तरवो यथार्याः वृन्दावनं सखि भुवो वितनोति कीर्तिं यद्देवकी सुतपदाम्बुजलब्धलक्ष्मी गोविन्दवेणुमनुमत्तमयूरनृत्यं प्रेक्ष्याद्रिसान्वपरदान्यसमस्तसत्त्वम् धन्या स्म मूढमतयोऽपि हरिण्य एता यानन्दनन्दनमुपात्त विचित्रवेषाम् आकर्ण्य वेणुरणितं सह कृष्णसाराः पूजां दधुर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्सवरूपशीलं श्रुत्वा च तत्क्वणितवेणुविचित्रगीतं देव्यो विमानगतय स्मरनुन्नसारा भ्रश्यत्प्रसूनकबरा मुमुहुर्विनीव्यः गावश्च कृष्णमुखनिर्गतवेणुगीतपीयूषमुत्तभितकर्णपुटैः पिबन्द्यः शाबास्नुतस्तनभय कबलास्मतस्थुर्गोविन्दमात्मनिदृशाश्रुकला स्पृशन्त्यः प्रायो बताम्बविहगा मुनयो वनेऽस्मिन् कृष्णेक्षितं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रवाणान् शृण्वन्त्यमीलितदृशो विगतान्यवाचः नद्यस्तदा ततुपधार्य मुकुन्दगीतमावर्तलक्षितमनोभवभग्नवेगाः आलिङ्गनस्थगितमूर्मिभुजैर्मुरारे
गृह्णन्ति पादयुगलं कमलोपहाराः दृष्ट्वा तपे व्रजपशून् सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तम् प्रेम प्रवृत्त उदित कुसुमावलीभिः सख्युर्व्यधात् स्ववपुषाम्बुद आदपत्रम् पूर्णापुलिङ्ग्य उरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्दर्शनस्मररुजस्तृणरोषितेन लिम्पन्त्य आनककुचेषु जहुस्तदाधिम् हन्तायमद्रिरबला हरिदासवर्यो यद्रामकृष्णचरण स्पर्शप्रमोदः मानं तनोति सह गोगणयोस्तयोर्यत् पानीयसूयवसकन्दरकन्दमूलैः गावोपगैरनुवनं नयतोरुदारवेणुस्वनैः कळपदैस्तनुभृत्सु सख्यः आस्पन्दनं गतिमता पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृन्दावनचारिणः वर्णयन्त्यो मिथो गोप्यः क्रीडास्तन्मयतां ययोः